नारायणीयम् अष्टचत्वारिंशदशकं नलकूबरमणिग्रीवयोः शापमोक्षम् रागम् आरभि। मुदासुरौघैस्त्वमुदारसम्मदैः उदीर्य दामोदर इत्यभिष्टुतः मृदूदरस्वैरमुलूखलेलगन् अदूरतो द्वौ ककुभावुदैक्षथाः कुबेरसूनुर्नळकूपराभिधः परो मणिग्रीव इति प्रथाङ्गतः महेशसेवाधिगतश्रियोन्मतौ चिरं किल त्वद्विमुखावखेलताम् सुरापगायां किल तौ मदोत्कटौ सुरापगायद्बहु यौवतावृतौ विवाससौ केळिपरौ स नारदो भवत्पदैकप्रवणो निरैक्षता भिया प्रियालोकमुपात्तवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवामवाप्तौ ककुभात्मतां चिरं हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् इति ऋतौ तौ भवदीक्षणस्पृहां गतौ व्रजान्ते ककुभौ बभूवतु अतन्द्रमिन्द्रद्रुयुगं तथाविधं समेयुषा मन्थरगामिना त्वया तिरायितो लोकरोधनिर्धुतौ चिराय जीर्णौ परिपातितौ तरु अभादिशाखिद्वितयं यदा त्वया तदैव तद्गर्भतलान्निरेयुषा महात्विषायक्षयुगेन तत्क्षणात् अभाजि गोविन्द भवानपि स्तवैः इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेधौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुत्तमाम् ततस्तरुद्धारणदारुणारव प्रकम्पि सम्पातिनि गोपमण्डले विलज्जितत्वज्जननी मुखे क्षिणा व्यमोक्षिनन्देन भवान् विमोक्षदः महीरुहोर्मध्यगतो पतार्भको हरेः प्रभावादपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात् इति 8चत्वारिंशदशकं समाप्तम्।